ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। आबाहुपुरुषाकारम् शङ्खचक्रातिधारिणम् सहस्रशिरसं श्वेतम् प्रणमामि पतञ्जलिम्। पतञ्जलयोगसूत्रः अथ समाधिपादः। अथ योगानुशासनम्। अथ योगानुशासनम्। योगश्चित्तवृत्तिनिरोधः। योगश्चित्तवृत्तिनिरोधः। तदा द्रष्टस्वरूपेऽवस्थानम्। तदा द्रष्टस्वरूपेऽवस्थानम्। वृत्तिसारूप्यमितरत्र। वृत्तिसारूप्यमितरत्र। वृत्तयः पञ्चतयः क्लिष्टाः क्लिष्टाः। वृत्तयः पञ्चतयः क्लिष्टाः क्लिष्टाः। प्रमाणविपर्ययविकल्पनिद्रा स्मृतयः। प्रमाणविपर्ययविकल्पनिद्रा स्मृतयः। प्रत्यक्षानुमानागमा प्रमाणानि। प्रत्यक्षानुमानागमा प्रमाणानि। विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठम्। विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठम्। शब्दज्ञानानुपादी वस्तुशून्या विकल्पः। शब्दज्ञानानुपादी वस्तुशून्या विकल्पः। अभावप्रत्ययालम्बनावृत्तिर्निद्रा। अभावप्रत्ययालम्बनावृत्तिर्निद्रा। अनुभूतविषयासम्प्रमोषः स्मृतिः। अनुभूतविषयासम्प्रमोषः स्मृतिः। अभ्यासवैराग्याभ्याम् तन्निरोधः। अभ्यासवैराग्याभ्याम् तन्निरोधः। तत्र स्थितौ यत्नोऽभ्यासः। तत्र स्थितौ यत्नोऽभ्यासः। स तु दीर्घकालनैरन्तर्यतत्कारासेविता दृढभूमिः। स तु दीर्घकालनैरन्तर्यतत्कारासेविता दृढभूमिः। दृष्टानुश्रविकविषयवितृष्णस्य वशीकारस्संज्ञा वैराग्यम्। दृष्टानुश्रविकविषयवितृष्णस्य वशीकारस्संज्ञा वैराग्यम्। तत्परम् पुरुषख्यातेर्गुणवैतृष्ण्यम्। तत्परम्
तत्परं पुरुषख्यातेर्गुणवैतृष्णम् वितर्कविचारानन्दास्मितारूपानुगमात् सम्प्रज्ञातः वितर्कविचारानन्दास्मितारूपानुगमात् सम्प्रज्ञातः विरामप्रत्ययाभ्यासपूर्वः संस्कारशेषोऽन्यः विरामप्रत्ययाभ्यासपूर्वः संस्कारशेषोऽन्यः भवप्रत्ययो विदेहप्रकृतिलयानाम् भवप्रत्ययो विदेहप्रकृतिलयानाम् श्रद्धावीर्यस्मृतिसमाधिप्रज्ञापूर्वक इतरेषाम् श्रद्धावीर्यस्मृतिसमाधिप्रज्ञापूर्वक इतरेषाम् तीव्रसंवेगानामासन्नः तीव्रसंवेगानाम् आसन्नः मृदुमध्यादिमात्रात्वात् तथोऽपि विशेषः मृदुमध्यादिमात्रत्वात् तथोऽपि विशेषः ईश्वरप्रणिधानात्वा ईश्वरप्रणिधानात्वा क्लेशकर्मविपाकाशयैरपरामृष्टः पुरुषविशेष ईश्वरः क्लेशकर्मविपाकाशयैरपरामृष्टः पुरुषविशेष ईश्वरः तत्र निरतिशयम् सर्वज्ञत्वबीजम् तत्र निरतिशयम् सर्वज्ञत्वबीजम् स पूर्वेषामपि गुरुः कालेनानवच्छेदात् स पूर्वेषामपि गुरुः कालेनानवच्छेदात् तस्य वाचकः प्रणवः तस्य वाचकः प्रणवः तज्जपस्तदर्थभावनम् तज्जपस्तदर्थभावनम् ततः प्रत्यक्चेतनादिगमोऽप्यन्तरायाभावश्च ततः प्रत्यक्चेतनादिगमोऽप्यन्तरायाभावश्च व्याधिस्त्यानसंशयप्रमादालस्याविरति भ्रान्तिदर्शनालब्धभूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेऽन्तरायाः व्याधिस्त्यानसंशयप्रमादालस्याविरति भ्रान्तिदर्शनालब्धभूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेऽन्तरायाः दुःखदौर्मनस्याङ्गमेजयत्वश्वासप्रश्वासा विक्षेपतः भुवः दुःखदौर्मनस्याङ्गमेजयत्वश्वासप्रश्वासा विक्षेपतः भुवः तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः मैत्री करुणामुदितोपेक्षाणाम् सुखदुःखपुण्यापुण्यविषयाणाम् भावनातश्चित्तप्रधादनम् मैत्री करुणामुदितोपेक्षाणाम् सुखदुःखपुण्यापुण्यविषयाणाम् भावनातश्चित्तप्रधादनम् प्रच्छर्दनविदारणाभ्याम् वा प्राणत्या
प्रच्छर्दनविदारणाभ्यां वा प्राणस्य विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धिनी विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थितिनिबन्धिनी विशोका वा ज्योतिष्मती विशोका वा ज्योतिष्मती वीतरागविषयं वा चित्तम् वीतरागविषयं वा चित्तम् स्वप्ननिद्राज्ञानालम्बनं वा स्वप्ननिद्राज्ञानालम्बनं वा यथा विमदध्यानाद्वा यथा विमदध्यानाद्वा परमाणुपरममहत्त्वान्तोऽस्य वशीकारः परमाणुपरममहत्त्वान्तोऽस्य वशीकारः क्षीणवृत्तेरभिजातस्येव मणेर्गृहीतृग्रहणग्राह्येषु तस्ततदञ्जनता समापत्तिः क्षीणवृत्तेरभिजातस्येव मणेर्गृहीतृग्रहणग्राह्येषु तस्ततदञ्जनता समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः सङ्कीर्णा सवितर्का समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः सङ्कीर्णा सवितर्का समापत्तिः स्मृतिपरिशुद्धौ स्वरूपशून्येवार्थमात्रनिर्बाधा निर्वितर्का स्मृतिपरिशुद्धौ स्वरूपशून्येवार्थमात्रनिर्बाधा निर्वितर्का एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता सूक्ष्मविषयत्वं चालिङ्गपर्यवसानम् सूक्ष्मविषयत्वं चालिङ्गपर्यवसानम् ता एव स बीजः समाधिः ता एव स बीजः समाधिः निर्विचारवैशाराद्येऽध्यात्मप्रसादः निर्विचारवैशाराद्येऽध्यात्मप्रसादः ऋतम्बरा तत्र प्रज्ञा ऋतम्बरा तत्र प्रज्ञा श्रुतानुमानप्रज्ञाभ्यामन्यविषया विशेषार्थत्वात् श्रुतानुमानप्रज्ञाभ्यामन्यविषया विशेषार्थत्वात् तज्जः संस्कारोऽन्यसंस्कार प्रतिबन्धी तज्जः संस्कारोऽन्यसंस्कार प्रतिबन्धी तस्यापि निरोधे सर्वनिरोधान्निर्बीजः समाधिः तस्यापि निरोधे सर्वनिरोधान्निर्बीजः समाधिः इति पातञ्जलयोगदर्शने समाधिपादो नाम प्रथमः पादः। श्रीगुरुभ्यो नमः। हरिः ओम्।